ॐ संस्कृतमुद्गलपुराण खण्डनौ योगचरितम् अध्याय सात्वा योगस्थितिवर्णनयोगम् श्रीगणेशाय नमः दक्ष उवाच स्थितिं वद महायोगिन् जीवन्मुक्तस्य सौख्यदां शुभाशुभकृतं तेन कुत्र गच्छति तत्परं कायिक वाचि मानसिक सांसर्गि प्रभो कर्मयोगी सर्व कीदति मुद्गल उवाच जीवनमुक्तः स्वयं योगी स्वेच्छाचारी सदा प्रारब्ध प्रेरित प्रारब्ध प्रेरता साक्षा वर्तते निदरा स्वयं ब्रह्मणि संस्थम चित्ते प्रतिष्ठती योगिनस् योगिनस्तत्कृतं सर्वं न कदा बन्धं भवेत् नर्वत्सर्वकर्तापि तथापि दोषवर्जितः ब्रह्मणि ब्रह्मभूतस् ब्रह्मणि ब्रह्मणि विवर्जितः प्रारब्धेन स्वयं योगी प्रेरितः पुण्यमाचरेत् तीर्थयात्रादिकं सर्वं યેવાચના દિન સદા શૌચ સમાયુક્તો નિર્મપરાયણ તથા પુણ્યજ ભોગમ ભુનક્તિ નો નિશ્ચિત અથ અથવા પૂર્વજે નહી પ્રારબેન નિયંત્રિતા પાની નિમાનંદા પ્રકૃ પ્રકૃ પ્રકુર્યાદ્વિ प्रकूर्याद्वी विधानी सह ब्रह्मा हत्यादिकं सर्वं मात्रुगमनकादिकं मध्यपानदिकं चौर्यं प्रकूर्यादेव योगता हा एवं पापसमाचारो यदि तिष्ठतिमान वहा योगी पाप फलम नैवो भुनक्ति नरवत कदा पूर्वजनमार्जिते नैवो प्रारब्धे न प्रजापते कारितं योगिना तत्र तेन किञ्चित् कृतं न च मरणे या मतिः प्राप्ता तादृशीं लभते गतिं नरो ययोगयुक्तो यो योगी ब्रह्मैव जायते इदं संशय इदं संशयनाशार्थं कथितं ब्रह्मणः सुतः योगिनां कर्मजं सर्वं महात्म्यम्ले मया योगी योग तो, न पापी कदाचन चरती धर्मनिष्ठा न संशय लोकोद्धार लोकोदार सर्वे योगि ना पर नाचरती कदा पापम पापम बलहन स्वभाव न धर्म चरती लोकोप लोकोपकारा स्वयं ब्रह्मपरायण कदाचि कदाचित संस्कारा पापम तेना परम न त्रापयुक्त तो सौ तदर्थ वर्णिता पुरा कि प्राणीना योगी दुखदायकमाचरे पापम पाप सयुक्त तो न भवेन्नश्चितं पुरा सर्वत्र गणनाथं स पश्च्यन्त्यनन्यचक् पश्चन्त् पश्चन्त् पश्च्यत् पश्चत, पश्चत्यनन्यचक्षुषा पुण्येन स पुण्येन सुखसंयुक्तं विश्वं भवति तच्चरेत् प्रारब्धं योगिनां दक्ष न भवेत् पापकारकं पुण्यचेष्टासमायुक्तं तेषां प्रारब्धमञ्जसा योगार्थं धर्मसंयुक्तो ब्रह्मार्पणविधानतः यतते जन्मसुप्राज्ञस्तदा योगी भवेन्नरः तस्य प्रारब् तस्य प्रारब्धकं दक्ष कुतो दुर्बुद्धिदायकं भवति स भवति च महायोगी धर्मयुक्तो भवेत् सदा अथ योगिजनानां ते स्थितिं वदामि सर्वदा कर्मयुक्तो यथा योगी भ्रान्तो नैव भवेत् कदा साधयित्वा महायोगं चित्तनिरोधकारकं पञ्चविधं परित्यज्य चित्तं योगी भवेन्दरः चित्ते चिन्तामणिं ज्ञात्वा सच्चितः सह सहसागतः तदाकारः स वै योगी तत्र ब्रह्मा तत्र ब्रह्मणि संरतः योगे भोगदं योगी प्रारब्ध योगीना शास्त्र शास्त्रसमत यदा हटयुगो योगी भवि प्रारब्धचाक देहपु देहपुदात्म हत्या लभेन्न च आयुषा संयुवा त्यजति निश्चितम् तथा योग संयुक्त न देहम तेजति प्रभु न प्रारब्धमति क्रम्य करोति किञ्चित करोति किञ्चिद करोति किञ्चिदं शांति युक्त स्वभावेन तिष्ठत्यत्र न संशयः यद्भावी तद्भवत्येवो माया मोह विवर्जितः देहपातेन किम्grayम देह, देह रक्षण क्षण रचित गणनाथन सदातादृश निश्चित युक्त शांतियुक्त स्वभात योग संयुक्त स्वधर्मे संस्थित क्रिया वर्णनाश्रमयुक्त योगी भवदी सदा स्वधर्मज कुरियात् कर्म देहा, देहा क देहा देह कर्मय प्रोतस्थो कर्मी कृतो संभवं कर्म कृतं भवति नयपी। यदि कर्म परित्यज तिषेद्योगपरायण तदा देह निपाने दे तदा देह निपातेन युक्तो भवेन संशय अ नभ क्षणरूपं यत् भवति कर्म निश्चितं जाग्रत स्वप्नादिकं सर्वं त्यक्त्वा जीवति तत क्रियते नेन यत् तिक्रियते न नयत् किंचित साक्रिय प्रकृति कृतीता अतः कर्ममयो देहस्तेन धर्म समाचरेत देह त्यागो यदि योगी भवेत् प्रभो सहने द्वन्वव भावस्य न समर्थ असवै स्मृतः अशांति संयुतः सोपि योगहीनो यथा नरः तथा द्वन्ववं समालोक्यः सहनेन समर्थकः गणेशेन कृतं सत् गणेशेन कृतं तस्येच्छया सर्वं च यद्भवेत् भवतुं तादृशं सर्वं सहे नित्यं सुशाङ्गितः स योगीशान्तिहीनो न प्रभवेत् क्वचिदंजसा ब्रह्मभूत महाश्रेष्ठा पावन सर्वेना अतो वर्णाश्रमस्थो यो योगी भवत्क्रिया ब्रह्मापणत हृदय ध्यान यदि धर्म संयुक्त कर्म, नाचरे तम क्रिम सामलोक्या त्यजेयुस्वर्मक अतो लोका अतो अतो लोकोपकारा योगी कर्म सचरे कर्मयुता कुवशा धर्मपालक्यको योगी सत्कर्म धर्मदम तादृश कर्म सर्वे क्यों विशेषतः तेन प्राण्य आनंद कर्म प्रजापते तदेव लो तदेव सर्वलोकाश्च मान्यं कुर्वन्ति निश्चितं ब्रह्मार्पणतया कर्म बन्धदं न भवेत् कदा ब्रह्मप्राप्तिकरं तस्य फलं प्रोक्तं मनीषिभिः योगिभिश्च कृतं कर्म लोकसङ्ग्रहकारणात् असक्ता मनसा नित्यं नैमित्तिकं न बन्धदं सदा ब्रह्ममयत्वेन तेन किञ्चित् कृतं न च देहस्वभावजो भावो भवेद्दस्य निरन्तरम् अन्यं मार्गं प्रवश्यामि ये निन्दति स्तुवन्ति तं योगिनं पापभोक्तारो भवन्ति पुण्यभोगिनः योगिना यत् कृतं पापं तत् स्प्रष्टुं न क्षमं कदा निन्दकास्तत् समाश्रित्य प्रतिष्ठेत् तस्य नित्यदा योगिना यत्कृतं पुण्यं तदेव तं न संस्पृशेत् स्तुवत् स्तुवतस्तान् समाश्रित्य नित्यं तिष्ठेत् स्वभावजम् अतो न योगिनां निन्दां कदा कुर्याद्विचक्षणः सेवासमाचरेत् तेषां तेन सौख्ययुतो भवेत् वने व, वने यदि स्थितो योगी प्रारब्धेन नियन्त्रितः फलादिकं तत्र भुञ्जन् क्षान्त्या तिष्ठेत् स नित्यदा तत्र निन्दाकरास्तस्य तथा सेवाकरा न च एक एव महायोगी शुभाशुभं समाचरेत् तदेव देहपात्यस्य योगिनश्च मृतं भवेत् शुभाशुभं मुपोषणसमन्वितम् एतत्ते कथितं दक्ष ब्रह्मीभूतस्य चेष्टितं कर्मयोगमयं पूर्णं श्रवणाशुभदं भवेत् अथ योगं प्रवक्ष्यामि ज्ञानात्मकमहकं ज्ञानात्मकमहकं ज्ञानात्मकमहं परं योगिभ्यः सुखदं पूर्णं शांति योग्यं विशेष तहा देहा कर्मात्मका प्रोक्तस तत्र योगम समाचरेद् ब्रह्मार्पणतया कर्मो चाचरण शांतिधार कहा ज्ञानं स्मृति मयम रुदितिष्ठति सर्वदा वि विवेकात्म मयम तत्र ज्ञानयोगम समाचरेद् रुदियद्यद् रुदियद्यद् भवेद ज्ञानं नानायोगार्थसौख्यदम् अथवा विषयार्थानं बोधकं तत् स सत्यजे सत् सन्त्यजेत् उत्पत्तिनाशसंयुक्तं ज्ञानं विषयबोधकं ब्रह्मसौख्यप्रदं ज्ञानं योगभू यो योगभूमिप्रभावजम् उपाधिसंयुतं चैकमनुपाधियुतं परम् त्यक् तत् त्यक् तत् त्यक्त्वा योगसंयुक्तो भवेद्योगिमहायशः ज्ञानानां सकलां च योगे ज्ञानमयः स्मृतः योगस्तत्र भवेल्लिन्नो ब्रह्मीभूतस्वभावतः ब्रह्मणि ब्रह्मीभूतोऽहं मम ज्ञानं कुतो भवेत् ज्ञानाभ्रान्तिकरं हस्तं त्यक्त्वा ब्रह्मपरो भवेत् अनेन विधिना अनेन विधिना सर्वं ज्ञानं त्यक्त्वा हृदि हृदिस्थितं शान्तियुक्तः स्वयं योगी तिष्ठे ब्रह्म परायणः कर्ता हम कदाचिवी कारयिता न निश्चित माया मोहयुता मं ते वंद वंदी कर्मकारिण अहम साक्षी शरीर से यदेह नृत भवे तन्मया नृत क्वापि ब्रह्मा हम परत पर यद्यमृति ई स मया नतस्याम संस्थि जीव सदा साक्षी स्वभात न, न समायुक्तो सयुक्त न कदा मोहवर्जिता मयया मं योगिनो न संशय एवं सदा महायोगी साक्षि साक्षिव हृदय ज्ञान योगस्थ हृदयज्ञानयोगस्थस्त्यक्त्वा स्फुर्तिभवं भ्रमं सर्वत्र रसहीनं यन् मनस्तस्य महात्मनः शान्त्या युक्तं भवेद्दश्च ब्रह्मेभूतस्य नित्यदा एषते कथितो योगो ज्ञानात्मको विशेषदः साक्षिवद्दे साक्षिवद्देहसंस्था इ स मया अतः परं समं योगं श्रुणु स्थिति परायण यमニャत्वा ब्रह्मभूतो यहा शांतिहिनो भवेन्न सः देहा कर्म त्रयस्तत्र कर्मयोगं समाचरेत मनोविवेक रूपम तु साक्षित्वं तत्र संचरेत अहम् ब्रह्म यदा दक्ष कुतस्तत्र भवेद्दिदं द्वन्द्वरूपं विशेषेण तस्य वक्ष्यामि रूपकं देहा देहाकर्ममयः प्रोक्तो विवेकः कर्मवर्जितः द्वन्द्वं ज्ञात्वा महायोगी समयोगं समाचरेत् देहे कर्मयोहं तु हृदि साक्षी मलः उभयो उभयोर् उभयोर्योगभावेन भवति किञ्चिदस् चिद किंचि किंचिदंजसा यदा विवेकहीनचे देह किंतु देह ही मन दी मन ज्ञा तमक आनंदमय भाव संस्थित तो तदात्मक उभर तथा स्वस्व्यापार प्रुता परो देहे कर्म मयो देहे कर्म मयो हम वही रुदिविवेकधार कहा द्विविधाम रचत्या मायाम सदानंदन सदानंदन धर्म कहा तयो हो समान भावे न समुचितो हम न समुश्य हा अनुपादे रुपादेश्वर्जितो ब्रह्म सौद्धिता अतः समम समाशित्यो वैहं त वैहं तकैर् भावतः याद्रुषं ससितं ब्रह्म ताद्रुषं तत्र चाचरे देहे कर्म करो भूत्वा रुधि साक्षीमयो भवेत उभयम् तत् परित्यज्जा नन्दावस्थां समाचरे यद्य दुभय भावाख्यं परम् तत्र योगमयो भूत्वा तिष्ठेदा आनंदसंयोता आनंदा नाम समायोगे ब्रह्मानंदा प्रकृतिता हा व्येशां प्रजानाथो तादृशम चाचरे द्रुधा मधिया संगयोगे नो प्रवर्तते सदा उभयम् चाचरे सर्वमुमा वर्जितोपि सह। न्दरूपाख्या कथिता योगिभिः पुरा ब्रह्मभूतः समास्थाय तिष्ठेतां शान्तिसंयुतः अतः परं प्रजा नाथावस्थां शृणु सुखप्रदां सजाख्यां महायोगी चाच्चरेत्तां विशेषतः देहः कर्ममयः प्रोक्तस्तत्र योगं समाचरे ब्रह्मार्पणतया नित्यं कर्मणां योगिसप्तमः हृदिसाक्षि स्वभावेन तिष्ठेत्तयोः परे ततः समभावं समाश्रित्यं त्रिशूत्रैद्धं प्रकीर्तितं तेषु विस्मृतिभावेन भ्रान्त्या वा विस्मृतं भवेत् विपरीतिं भवेद्वापि ततः खेदं न धारयेत् त्रिविधं मायया युक्तं पराधीनं प्रकीर्तितम् तूरियम स्वाधीन रूपाख्यं प्रोक्तं शास्त्रेषु सर्वदा तुरियेच्छया त्रिधाभूतं चलत्यत्र न संशयः स्वस्वपराद्भद संयुक्तं सदा भ्रांतमिवस्थितं न कस्याहं कृतस्तस्य तुरियस्य कदाचन या कृते कर्म तादृशं फलमश्नुते अतः प्रारब्धयोगेन विस्मृतोऽहं स्थितिं परां योगरूपां च तुर्येण प्रेरितः सर्वधारिणा अथवा ज्ञानमोहेन विपरीतं कृतं मया त्यक्त्वा योगस्थितिं पूर्णां प्रारब्धं तत्र मुखक्य मुखक्यं मुखक्यं प्रारब्धधारकं प्रोक्तं तुरीयं नात्र संशयः तयेच्छया च यज्जात तयेच्छया च यज्जातं तदेवं योगदं भवेत् पराधीनोऽहमत्यन्तं तुर्येच्छया समान् तुर्येच्छया समन्वितः करोमि कर्म करोमि कर्मसाक्षित्वमानन्दं करो वा न संशयः सदा स्वाधीनभावेन तिष्ठति ब्रह्मतुर्यगम् तुरीयः खेलकं प्रोक्तं तस्य किं बन्धनं भवेत् यज्जातं तत्कृतं तेन तुरीयेण न संशयः तत्र कुत्र स्थितोहं तु स्वेच्छया क्रीडति प्रभुः इयं तु सहजावस्था कथिता ते प्रजापते यज्जातं तत्र सा प्रोक्ता न कृता तदपि ययो यत्कृतं सहजातेन स्वयमेव प्रवर्तते योगस्तेन समाख्याता सहजा तुर्यसंज्ञिता अतः परं ब्रह्मभूतं स्वानन्दाख्यं प्रकीर्तितं तत्र योगस्वरूपाख्यां स्थितिं शृणु सुखप्रदां सुखप्रदां स्वाधीनं तुर्यभावाख्यं पराधीनं त्रिधामतं तेषां योगे निजास्मस्थो भवेद्योगिनि स्मसु त्रिविधं खेलरूपं तु तुर्याल खेलक उच्यते तयोर्योगे प्रजानाथ स्वानन्दस्थो भवेन्नर्हा ब्रह्मणि ब्रह्मभूतस्य योगनश्च कुतो भवेत् स्वाधीनं तु पराधीनं मायायुक्तं न संशयः योगस्थितिं समाश्रित्य बुधश्चत्वारि चाचरेत् तेषां संयोगरूपेण तिष्ठेत्तेषु महात्मवान् कर्मयोगं समाश्रित्य देहचेष्टां समाचरेत् ज्ञानयोगं तथाश्रित्य साक्षित्वं बुधः समयोगं समाश्रित्य आनन्दम् आचरेत् परं सहजं स समाश्रित्य विपरीतेन शोकभाक् चतुर्भिः संयुतो भूत्वा चतुर्भिव चतुर्भिवर्जितस्तथा तीस्थेयोग मई मध्यक्षा अवस्था सर्वदा अवस्था निजरुपेतु कुतो अवस्था प्रधार कहा तयोर तो योगे योग ते प्रकृतिता चतुर मई योगावस्था हीना योगा अवस्था प्रकृतिता योगी भिस्ताम नो भवेन्न सः अधुना शृणुयोगस्थामवस्थां द्वितीयां पराम् अयोगधारिकां पूर्णां सदा निवृत्तिदायिकां ब्रह्मणि ब्रह्मभूतो योगीं तां संशयेत्परां यदा निवृत्तिसंयुक्तः नो भवेन्न सः ब्रह्मणि ब्रह्मसंस्थं तन्ना गुनः मया ब्रह्मभूत योवस्थाया धारक कुत ये कुरियाच्च त्र नैवावलोक मनि पंचके पंचक पंचकेशुम ना पंचक पंचके ना पंचक पंच ग्वे तत ततस्तत्कृतमञ्जसा कुतो मयि प्रदुष्येतादार्यनिवृत्तिगो भवेत् जीवनं मरणं जन्म योगो योगात्मिका परा अवस्था मे कृतो मायामोह युक्तं स्मृतं बुधैः अथ योगमयीं पूर्णाम पूर्णावस्था शुणुमानद संयोगीनाता यो भवन्न सह ब्रह्मणि ब्रह्मभूत मयि मै मयाम परम पंचक भाति तो भाति मयाहन मोगक विधि निषेध संयुक्त चित्तिदा विधिषेधनमू तदेव जायते मुधा देहे कर्मयोगस्य ज्ञानो गुरुदिजायते उभयत्र समश्चैव तुर्येषु सजात्मकः सर्वसंयोगभावेषु स्वानन्दाख्यः प्रवर्तते निवृत्तिशु ययोगाख्यौ योगेषु शान्तियोगकः एवं नानाविधं योगं समास्थाय महामतिः योगी शानत्या समातिष्ठेद ब्रह्मी भूत योगस्थित सख्या ब्रह्मी भूत सुख प्रदा विधिना देह निर्वाहो योगिना भवि वर्णाश्रमस्थि योगी चाचरे स्थित मुतम लोकसंग्रहकार यदा वर्णाश्रम त्यक्त पंचम आश्रम धारक न तस्थिप तो कदाचिन्नात्र संशय विधि निषेधहीनोय विनायको भवि सदा यद्य कुरिया सतत सर्वं योगरूपं भवेत् सदा यदि स्थितिसमायुक्तो वेदादिषु प्रमाणतः यदा विधियुक्तः सोऽपि भवेत् पश्य प्रजापते यदा स्थितिविहीनोऽयं तिष्ठेत् संस् तिष्ठेत् सं कथितं परं वेदेषु सनिषेधेन तदा युक्तो भवेत् परः अतः स्थिति योगी स्थितिहीनो यथा रुचि वर्माश्रमान् परित्यज्य तिष्ठेद्विनायको य यथा शान्त्या नित्यं चरेत् सर्वं मनसि स्थितस् मनसि स्थित् मनसि मनसि स्थितमञ्जसा विधिनिषेधहीनश्च ब्रह्मनिरसधारकः एतत्सर्वं समाख्यातं योगिनां चेष्टित्तं महत् ब्रह्मभूतात् परं पूर्णं चरेदेवं देवं निरन्तरं शृणुयाद्यः पठेद्वापि स सर्वं हिप्स, हिप्सितं लभेत् अन्ते योगमयो भूत्वा तिष्ठेत् स गणपेरतः ತತ್ಸದಿತಿ ಶ್ರೀಮದೇ ಪುರೋಪನಿಷದಿ ಶ್ರೀಮನ್ಮೌದ್ಗಲೇ ಮಹಾಪುರಣೆ ನವಮೇ ಖಂಡೇ ಯೋಗಚರಿತೆ ಮುಗಲದಕ್ಷ ಸಂವಾಮೃತರ್ಣನ ಯೋಗೋ ನಾಮ ಸಪ್ತಮೋಧ್ಯಾ ಯೋಗಗೀತುಪನಿಷತ್ಸು ಸುಗಮಾು ತೃತೀಯಧ್ಯಾ